कृष्णद्वादश मञ्जरीस्तोत्रम्। दुराशान्दो मुष्मिन् विषयविसरावर्तजठरे तृणाच्छन्ने कूपे तृणकबललुब्धः पशुरिव पतित्वा किद्ये सावगतिरित उद्धृत्य कलयेः कदा मां कृष्ण त्वत्पदकमललाभेन सुखितं कथञ्चिद्दच्चित्ते कमलभवकामान्तकमुकाः वहन्तो मज्जन्ति स्वयमनवदौ हर्षजलदौ क्व दद्रिव्यश्रीमच्चरणकमलं कृष्ण भवतः क्व चाहं तत्रेहा मम शुन इवाखण्डलपदे दुरापस्त्वं कृष्ण स्मरहरमुखानां तदपि ते चतिः कारुण्यादगतिरिति मां लालयसि चेत् प्रपश्यन् रत्यायां शिशुमगतिमुद्यामरुदितं न साम्राज्यप्यङ्के दददुरुदयः सान्वयति किं प्रतिश्वासं नेतुं प्रयतनदुरीनः पितृपति विर्पत्तीनां व्यक्तं विहरणमिदं तु प्रतिपदं तथा हेयव्यूहा तुनर्यमिहा ताप्यभिरमे हतात्मा कृष्णैतां कुमतिमपहन्या मम कदा विदेशारद्यस्त्वं प्रणयविनयाभ्यां भजसि यान् प्रियस्ते यत्सेवि विमत इतरस्तेषु तृणदीः किमन्यत् सर्वापि त्वदनभिमतैव स्थितिरहो दुरात्मैवं ते स्यां यदुवर दयार्हः कथमहं विनिन्दत्वे तुल्याधिकविरहिता ते खलु कलाः तथा भूतं कृत्यं तदपि सह तेरैव वसतिः तदेवानुष्ठेयं मम भवति नेहास्त्यरुचिर यहो तिङ्गां कुर्वे किमिव न तदा दया कृष्णमयि ते त्वदाख्याभिख्यान त्वदमुगुणास्त्वादनभवत् सपर्याद्यासक्ता जगति काति वानन्दजलदौ न केलेन्येवं दुर्व्यसनहुत भूगर्भपतित स्त्वहं सीधाम्येको यदुवर दयेता मम कदा कदा वा निर्हेतुन्मिषत करुणालिङ्गितभवत् कटाक्षालम्बेन व्यसनगः नान्तिर्न गत इतः हताशेषग्लानिन्यमृतरस निष्यन्दशिशिरे सुखं पदाम्बोजे यदुवर कदासानि विहरन् अनित्यत्वं जानन्नति दृढमदर्पः सविनयः स्वके दोषेऽभिज्ञः पुरजुषितु मूढः सकरुणः सतां दासः शान्तः सममतिरजस्रं तव यथा भजेयं पादाब्जं यदुवर दयेता मम कदा करालं दावग्निं कवलितवता देव भवता परित्राप गोपाः परमकृपया किन्न हि पुरा मदीयान्तर्वैरिप्रखरवदनं किं कवलयन् दया सिन्धो गोपी दयति वद गोपायसि न मां न भीरारुहांसं नदति शमने नाप्युदयते जुगुप्सा देहस्या शुचिनिचयभावे स्फुटतरे अपि व्रीडा नोदेत्यवमति शते सत्यनुपदं क्व च मे स्यात् त्वद्भक्तिः कथमिव कृपा कृष्णमयि ते बलीयस्यत्यन्तं मदतपटली तद्यदुपते परित्रातुं नो मां प्रभवसि तथा नो दययितुम् अलाबाधार्तीनामिदमनुगुणनन्दमयि ते कियद्यौस्त्यं दिक्मां त्वयि विमतमात्मद्रुहमिमम्।